श्रीशैलेशदयापात्रम् धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रवणम् वन्दे रम्यजामातरम् मुनिम्। लक्ष्मीनाथसमारम्भाम् नाथयामुनमध्यमामस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। यो नित्यमच्युतपदाम्बुजयुग्मरुग्मव्यामोहतस्तदितराणि तृणाय मेणे। अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम्। आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। श्रीपराशरभट्टार्यः श्रीरङ्गेशपुरोहितः श्रीवत्साङ्कसुतः श्रीमान् श्रेयसे मेऽस्तु भूयसे। श्रीलक्ष्मीसहस्रनामस्तोत्रम्। अस्य श्रीमहालक्ष्मीसहस्रनामस्तोत्रमहामन्त्रस्य श्रीमहाविष्णुर्भगवान् ऋषिः, अनुष्टुप् छन्दः, श्रीमहालक्ष्मीर्देवता, श्रीं बीजं, ह्रीं शक्तिः, ह्रैं कीलकं, श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। पद्मानने पद्मकरे सर्वलोकैकपूजिते सान्निध्यं कुरु मे चित्ते विष्णुवक्षस्थलस्थिते। भगवद्दक्षिणे पार्श्वे श्रीदेवीं सहसोत्थिताम् ईश्वरीं सर्वभूतानां जननीं सर्वदेहिनां चारुस्मितां चारुदतीं चारुनेत्राणनभ्रुवं सुकपोलां सुकर्णाग्रन्यस्तमौक्तिककुण्डलां सुकेशां चारुबिम्बोष्ठीं रक्ततुङ्गघनस्तनीम् अलगाग्रैरलिनिभैरलङ्कृतमुखाम्बुजां लसत्कनकसकाशपीनसुन्दरकन्धरां निष्कुरण्ठीस्तनालम्भिमुक्ताहारविराजितां नीलकुन्तलमध्यस्तां माणिक्यमकुटोज्ज्वलां शुक्लमाल्याम्बरधरां तप्तहाटकवर्णिनीम् अनन्यसुलभैस्तैर्गुणैः साम्बयुतां जिनैः अनुरूपानवद्याङ्गीं हरेर्नित्यानपायिनीम्। श्रियै नमः। श्रीर्वासुदेवमहिषी पुंप्रधानेश्वरेश्वरी अचिन्त्यानन्तविभवा भावा भावविभाविनी। अहं भावात्मिका पद्मा शान्तानन्तजितात्मिका ब्रह्मभावङ्गता त्यक्तभीता सर्वजगन्मयी षाड्गुण्यपूर्णा त्रय्यन्तरूपात्मनपगामिनी एकयोग्या शून्यभवाकृतिस्तेजः प्रभाविनी। भाव्यभावकभावात्मभाव्या कामधुगात्मभूः भावाभावमयी दिव्या भेद्यभेदकभावगा जगत्कुटुम्बिन्यखिलाधारा कामविजृम्भिनी पञ्चकृत्यकरी पञ्चशक्तिमय्यात्मवल्लभा। भावाभावानुगा सर्वसम्मतात्मोपगूहिनी अपृथक्चारिणी सौम्या सौम्यरूपा व्यवस्थिता आद्यन्तरहिता देवी भवभाव्यस्वरूपिणी महाविभूतिः समतां गजा ज्योतिर्गणेश्वरी सर्वकार्यकरी धर्मस्वभावात्माग्रतस्थिता आज्ञासमविभक्ताङ्गी ज्ञानानन्दत्रियामयी स्वातन्त्र्यरूपा देवोरस्थिता तद्धर्मधर्मिणी सर्वभूतेश्वरी सर्वभूतमातात्ममोहिनी सर्वाङ्गसुन्दरी सर्वव्यापिनी प्राप्तयोगिनी विमुक्तिदायिनी भक्तगम्या संसारतारिणी धर्मार्तवादिनी व्योमनिलया व्योमविग्रहा पञ्चव्योमपदी रक्षव्यावृत्तिः प्राप्य पूरिणी आनन्दरूपा सर्वाप्तिशालिनी शक्तिनायिका हिरण्यवर्णा हैरण्यप्राकारा हेममालिनी। प्रस्फुरप्ता भद्रहोमा वेशिनी रजतस्रजा स्वाज्ञाकार्यमरा नित्यसुरभिर्व्योमचारिणी योगक्षेमवहा सर्वसुलभेच्छक्त्रियात्मिका। महासमूहा निखिलप्ररोहा वेदगोचरा विस्मयाधायिनी ब्रह्मसंहिता सुगुणोत्तरा प्रज्ञापरिमितात्मानुरूपा सत्योपायार्जिता मनोज्ञेया ज्ञानगम्या नित्यमुक्तात्मसेविनी कर्तृशक्तिः सुगहना भोक्तृशक्तिर्गुणप्रिया ज्ञानशक्तिरनौपम्या परशक्तिर्निरामया अकलङ्का महाशक्तिर्निराधारा विकासिनी महामाया महानन्दा ब्रह्मनीतिर्निराश्रया एकस्वरूपा त्रिविधा सङ्ख्यातीता निरञ्जना आत्मसक्ता नित्यशुचिर्निर्विकल्पा सुखोचिता नित्यशान्ता निस्तरङ्गां निर्भिन्ना सर्वभेदिनी असङ्कीर्णा विधेयात्मा निषेध्या सर्वपावनी निष्कामना सर्वरसा भेद्या सर्वार्थसाधिनी अनिर्देश्या परिमिता निर्विकारा त्रिलक्षणा अभयङ्करी स्त्रीस्वरूपा व्यक्ता सदसदाकृतिः अप्रतर्क्या प्रतिहता नियन्त्री यन्त्रवाहिनी हार्दमतिर्महामूर्तिरव्यक्ता विश्वगोपिनी वर्धमानानवद्याङ्गी निरवद्या त्रिवर्गदा अप्रमेयामृतदुधा कृटस्था कुलनन्दिनी अविगीता तन्त्रसिद्धा योगसिद्धामरेश्वरी विश्वसूतिस्तर्पयन्ती नित्यतृप्ता महोषधीः शब्दात्यया शब्दसहा कृतज्ञा कृतलक्षणा त्रिवर्तिनी त्रिलोकस्था भूर्भुवस्वरयोनिजा अग्राह्याग्राहिकानन्दाह्वया सर्वार्तिशायिनी व्योमपद्माकृतधुरा पूर्णकामा महेश्वरी सुवाच्या वाचिका अत्यकथना सर्वपावनी लक्ष्यमाणा लक्षयन्ती जगज्ज्येष्ठा शुभावहा जगत्प्रतिष्ठा भुवनभर्त्री गूढप्रभाविनी त्रिया योगात्मिकामृता हृदब्जस्था महाक्रमा परमद्यौः प्रथमजा परमाप्ता जगन्निधिः आत्मनपायिनी तुल्यस्वरूपा समलक्षणा तुल्यवृत्ता समवया मोदमाना खगध्वजा तुल्यचेष्टा तुल्यशीला वरदा कामरूपिणी समग्रलक्षणानन्ता तुल्यभूतिः सनातना महर्द्धिः सत्यसङ्कल्पा भूमिजा परमेश्वरी जगन्माता सूत्रवती भूतधात्री यशस्विनी महाभिलाषा सावित्री प्रधाना सर्वभासिनी नानावपुर्बहुविधा सर्वज्ञा पुण्यकीर्तना भूताश्रया हृषीकेशा अशोका स्वाङ्गिवाहिका ब्रह्मात्मिका पुण्यजनी सत्यकामा समाधिभूः हिरण्यगर्भा गम्भीरा गोधूली कमलासना जितक्रोधा कुमुदिनी वैजयन्ती मनोजवा धनलक्ष्मी स्वस्तिकरी राज्यलक्ष्मीर्महासुती जयलक्ष्मीर्महागोष्ठी मधोनी माधवप्रिया पद्मगर्भा वेदवती विविक्ता परमेष्ठिनी सुवर्णबिन्दुर्महती महायोगिप्रिया नघा पद्मे स्थिता वेदमयी कुमुदा जयवाहिनी संहतिर्निर्मिता ज्योतिर्नियतिर्विविधोत्सवा रुद्रवन्द्या सिन्धुमती वेदमाता मधुव्रता विश्वम्भरा हैमवती समुद्रेच्छ विहारिणी अनुकूला यज्ञवती शतकोटिः सुपेशला धर्मोदया धर्मसेवा सुकुमारी सभावती भीमा ब्रह्मस्तुता मध्यप्रभा देवर्षिवन्दिता देवभोग्या महाभागा प्रतिज्ञा पूर्णशेवधिः सुवर्णा रुचिरप्रख्या भोगिनी भोगदायिनी वसुप्रणोत्तमवधूर्गायत्री कमलोद्भवा विद्वत्प्रिया पद्मचिह्ना वरिष्ठा कमलेक्षणा। पद्मप्रिया सुप्रसन्ना प्रमोदा प्रियपार्श्वगा। विश्वभूषा कान्तिमती कृष्णा वीणारवोत्सुका। रोचिष्करी स्वप्रकाशा शोभमाना विहङ्गमा। देवाङ्गस्था परिणतिः कामवत्सा महामतिः। ईल्वलीत्पलनाभाधीशमणी वरवर्णिनी। स्वनिष्ठा पद्मनिलया सद्गतिः पद्मगन्धिनी। पद्मवर्णा कामयोनिश्चण्डिका चारुकोपना। रतिस्नुषा पद्मधरा पूज्या त्रैलोक्यमोहिनी। नित्यकन्या बिन्दुमालिन्यक्षया सर्वगन्धिनी। गन्धात्मिका सुरसिका दीप्तमूर्तिः सुमध्यमा। पृथुश्रोणी सौम्यमुखी सुभगा विष्टरश्रुतिः। स्मितानना चारुगतिर्निम्ननाभिर्महास्तनी। स्निग्धवेणी भगवती सुकान्ता वामलोचना। पल्लवाङ्घ्रिः पद्मानना पद्मभोदा महाप्सराः। सरस्वती चारुहासा शुभट्टष्ठिः ककुद्मिनी। कम्बुग्रीवा सुजघना रक्तपाणिर्मनोरमा। पद्मिनी मन्दगमना चतुर्दंष्ट्रा चतुर्भुजा। शुभरेखा विलासभ्रुः शुकवाणी कलावती। ऋजुनासा कलरवा वरारोहा तलोदरी। सन्ध्याबिम्बाधरा पूर्वभाषिणी श्रीसमाह्वया। इक्षुचापा सुमशरा दिव्यभूषा मनोहरा। वासवी पाण्डरच्छत्रा करभोरुस्तिलोत्तमा। सीमन्तिनी प्राणशक्तिर्विभीषिण्यसुधारिणी। भद्रा जयावहा चन्द्रवदना कुटिलालका। चित्राम्बरा चित्रगन्धा रत्नमौलिसमुज्ज्वला। दिव्यायुधा दिव्यमाल्या विशाखा चित्रवाहना। अम्बिका सिन्धुतनया निःश्रेणी सुमहासिनी। सामप्रिया नवमृगी सर्वसेव्या वराङ्गना। गन्धद्वारा दुराधर्षा नित्यपुष्टा करीषिणी। देवजुष्टा दिव्यवर्णा दिव्यगन्धा स्वकर्दमा। अनन्तरूपानन्तस्था सर्वदानन्तसङ्गमा। यज्ञाशिनी महावृष्टिर्सर्वपूज्या वषट्प्रिया। योगप्रिया वियन्नाभिरनन्तश्रीरतीन्द्रिया। योगिसेव्या सत्यरता योगमाया पुरातनी। सर्वेश्वरी सुतरुणी शरण्या धर्मदेवता। सुतरा संवृतज्योतिर्योगिनी योगसिद्धिदा। सृष्टिशक्तिर्द्योतमानभूता मङ्गलदेवता। संहारशक्तिः प्रबला निरुपाधिः परावरा। उत्तारिणी तारयन्ती शाश्वती समितिञ्जया। महाश्रीरजहत्कीर्तिर्योगश्रीर्सिद्धिसाधिनी। पुण्यश्रीर्पुण्यनिलया ब्रह्मश्रीर्ब्राह्मणप्रिया। राजश्रीराजकलिता फलश्रीस्वर्गदायिनी। देवश्रीरद्भुतकथा देवश्रीश्रुतिमार्गिणी। तमोपहाव्ययनिधिर्लक्ष्मणा हृदयङ्गमा। मृतसञ्जीविनी शुभ्रा चन्द्रिका सर्वतोमुखी। सर्वोत्तमा मित्रविन्दा मैथिली प्रियदर्शना। सत्यभामा देवदेद्या सीता प्रणतपोषिणी। मूलप्रकृतिरीशाना शिवदा दीप्रदीपिनी। अभिप्रिया स्वैरभृत्ति रुक्मिणी सर्वसाक्षिणी। गाजन्धरिणी परगतिस्तत्त्वगर्भा भवा भवा। अन्तर्वतिर्महामुद्रा विष्णुदुर्गा महाबला। मदयन्ती लोकधरिण्यदृश्या सर्वनिष्कृतिः। योगनिद्रा योगरता ब्रह्मचर्या दुरत्यया। सिंहपिञ्छा महादुर्गा जयन्ती खगवाहिनी। जगत्प्रिया विरूपाक्षी सुवर्णा क्रूरतापिनी। कात्यायनी कालरात्रिर्निशिदृष्टा करालिका। त्रिशूलिनी खड्गधरा महाकालिन्द्रमालिनी। एकवीरा भद्रकाली सौनन्दी उल्लसद्गदा। नारायणी जगत्पूरिण्युर्वरा द्रुहिणप्रसूः। यज्ञकामा लेलिहाना तीर्थकर्युग्रविक्रमा। गरुत्मद्वुदयाद्युग्रा वाराही मातृभीषिणी। अश्वतन्त्रा रथन्त्रान्ता विष्णुत्रान्तोरुचारिणी। वैरोचिनी नारसिंही जीमूता शुभदेक्षणा। दीजाविधा विश्वशक्तिर्निजशक्तिः सुदर्शिनी। प्रतीतिर्जगती वन्यधारिणी कालिनाशिनी। अयोध्याच्छिन्नसन्ताना महारत्ना सुखावहा। राजवर्त्यर्क प्रतिभा विनयत्री महाशना। अमृतस्यन्दिनी सीमा यज्ञगर्भा समीक्षणा। आकूतिर्ऋग्यजुःसाम घोषा रामवधूत्सुका। सोमपा माधवी नित्यकल्याणी कमलार्चिता। योगरूढिस्वार्थजुष्टा वह्निवर्णाजितासुरा। यज्ञविद्या गुह्यविद्याध्यात्मविद्या कृतागमा। आप्ययोनी कलातीता सुमित्रा परभक्तिदा। काङ्क्षमाणा महामाया कोलकामात्मरावती। सुर्वायाधुस्वप्नहरा देवकी वसुदेवता। सौदामिनी मेघरता ऋग्धिदा दैत्यमर्दिनी। श्रेयस्करी चित्रलीलैकायिनी रत्नपादुका। मनस्य मना तुलसी रोगनाशिन्युरुप्रता। तेजस्विनी सुखोज्ज्वला मन्दरेखामृताशिनी। ब्राह्निष्टा वह्निशमनी जुषमाणा गुणाप्त्यया। कादम्बरी ब्रह्मरता त्रिधात्युज्ज्वलहस्तिका। अक्षोभ्या सर्वतो भद्रा वयस्य स्वस्ति दक्षिणा। सहस्रास्या ज्ञानमाता वैश्वानर्यक्षवर्तिनी। प्रत्यग्वरा वारणवत्यनसूया दुरासदा। अरुन्धती कुण्डलिनी भव्या दुर्गतिनाशिनी। मृत्युर्जया त्रासहरा निर्भया सूत्रसृदिनी। एकाक्षरा सुपुरन्ध्री सुरपक्षा वरातुला। सकृद्धिभासा प्रद्युम्ना हरिभद्रा धुरन्धरा। बिल्वप्रियावणी चक्रहृदया कम्बु तीर्थघा। सर्वमन्त्रात्मिका विद्युद्यशोदा सर्वरञ्जिनी। ध्वजच्छत्राश्रया भूमिर्वैष्णवी सद्गुणोज्ज्वला। सुषेणालोकविदिता कामसूर्जगदादिभूः। वेदान्तयोनिर्जिज्ञासा मनीषा समदर्शिनी। सहस्रशक्तिरावृत्तिः सुस्थिरा श्रेयसां निधिः। रोहिणी रेवती चन्द्रसोदरी भद्रमोदिनी। आर्या गव्यप्रिया विश्वभाविनी सुवभाविनी। सुप्रदृश्या कामचारिण्यप्रमत्ता ललन्तिका। मोक्षलक्ष्मीर्जगद्योनिर्व्योमलक्ष्मीः सुदुर्लभा। मोक्षलक्ष्मीर्जगद्योनिर्व्योमलक्ष्मीः सुदुर्लभा। भास्करी पुण्यगेहस्था मनोज्ञा विभवप्रदा। लोकस्वामिन्यच्युतार्था पुष्कला जगदाकृतिः। विचित्रहारिणी कान्ता पाविना भूतभाविना। प्राणिना प्राणदा विद्वद्विश्वब्रह्माण्डवासिनी। सम्पूर्णा परमोत्साहा श्रीपतिः श्रीमतिश्रुतिः। श्रयन्ती श्रयमाणाक्ष्मा विश्वरूपा प्रसादिनी। हर्षिषी प्रथमा सर्वा विशाला कामवार्णिनी। सुप्रतीका पृस्निमतिर्निर्वृत्तिर्विविधा परा। सुजज्ञा मधुरा श्रीदा देवरातिर्महामनाः। स्थूला सर्वाकृतिः सूक्ष्मा निम्नगव्या तमोनुदा। तुष्टिर्वागीश्वरी पुष्टिः सर्वाद्या स्वरुशोषिणी। शक्त्यात्मिका शब्दशक्तिर्विशिष्टा वायुमध्यमा। आन्वीक्षिकी त्रयी वार्ता दण्डनीतिर्नियामिका। व्याली सकर्षिणी द्योता महादेव्यपराजिता। कपिला पिङ्गला स्वस्था बलाकी घोषनन्दिनी। अजिताकर्षिणी शान्तिर्गरुडा गरुडासना। ह्लादिन्यनुप्रहा नित्या ब्रह्मा विद्या हिरण्मयी। मही शुद्धविधा पृथ्वी शतानन्दांशुमालिनी। यज्ञाश्रया ख्यातिपरा रतक्या धृष्टिस्त्रिकालगा। सम्बोधिनी शब्दपूर्णा विजयां मतीकला। शिवा स्तुतिप्रिया ख्यातिर्वैजयन्ती पुनर्वसूः। दीक्षा भक्तार्तिहा रक्षा परीक्षा यज्ञसम्भवा। आर्द्रा पुष्करिणी पुण्या गण्या दारिद्र्यभञ्जिनी। धन्या मन्या पद्मनेमी भार्गवी वंशवर्धिनी। तीक्ष्णापवृत्तिः सत्कीर्तिर्निधिसेव्याघनाशिनी। संज्ञा निःसंशया पूर्वा वनमाला वसुन्धरा। पृथिवी महोत्कटाहल्या मण्डलाश्रितमानदा। सर्वा नित्योदिता दारा जृम्भमाणा महोदया। चन्द्रकान्तोदिता सूर्या चतुरश्रा मनोजवा। बालकुमारी युवतिः करुणा भक्तवत्सला। मेदिन्युपनिषन्मिश्रा सुमवीरुर्धनेश्वरी। दुर्मर्षिणी सुचरिता बोधा शोभा सुवर्चला। यमुनाक्षौहिणी गङ्गा मन्दाकिन्यमलाशया। गोदा गोदावरी चन्द्रभागा काव्येर्युदन्वती। सिनिवाली कुहूराका वारणा सिन्धुमध्यमा। पूर्तिर्मायात्मिका स्फूर्तिर्ख्याख्या सूत्रा प्रजावती। वृद्धिस्थितिर्ध्रुवा बुद्धिस्त्रिगुणा गुणगह्वरा। अमोघा शान्तिदा संज्ञा ज्ञानदोत्कर्षिणी शिवा। प्रकृतिर्भामिनी लोला कमला कामधुग्विधिः। प्रज्ञा रामा परा सन्ध्या सुभद्रा सर्वमङ्गला। नन्दा भद्रा जया रिक्ता तिथिपूर्णा ऋतम्भरा। काष्ठा कामेश्वरी निष्ठा काम्या राम्या धरा स्मृतिः। शाङ्खिनी चत्रिणी श्यामा सामा गोत्रा रमा धृतिः। शान्तिदा स्तुतिः सिद्धिश्च विराजात्युज्ज्वलाश्व्यया। वाणी गौरीन्दिरा लक्ष्मी मेघा श्रद्धा प्रमाद्युतिः। स्वधा स्वाहा रतिरुषा वसुर्विद्या धृतिः सभा। शिष्टा इष्टा शुची धात्री सुधारा क्षोण्यजामृता। रमण्येका शारदाम्बा सुमेधाद्या शुभाक्षरा। रत्नावली भारतीडा धीरा धीः केवलात्मदाः। या सा शुद्धिः सोऽस्मिता का नीला राधामृतोद्भवा। विभूतिर्निष्कला रम्या रक्षा सुविमला क्षमा। प्राप्तिर्वासन्तिका लेखा भूरिबीजा महाङ्गदा। वरधुर्या स्वधाह्निर्भूः कामिनी शोकनाशिनी। माया प्रीतिरसहना नर्मदा गोकुलाशया। अर्कप्रभारसेभा श्रीनिलयेन्दुप्रभाद्भुता। श्रीः कृशानुप्रभा वज्रलम्भना सर्वभूमिदा। भोगप्रिया भोगवती भोगीन्द्रशयनासना। अश्वपूर्णा रथमध्या हस्तिनादप्रबोधिनी। सर्वलक्षणलक्षण्या सर्वलोकप्रियङ्करी। सर्वमङ्गलमाङ्गल्या दृष्टा दृष्टफलप्रदा। ॐ श्रीरङ्गनायक्यै नमः। श्रीमते रम्यजामातृमुनीन्द्राय महात्मने श्रीरङ्गवासिने भूयात् नित्यश्रीर्नित्यमङ्गलम्। मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्।